विशापहारस्तोत्र रचयिता महाकवि धनंजय जी। स्वात्मस्थितः सर्वगतः समस्तव्यापारवेदी विनिवृत्तसंघ प्रवर्तलोका प्रवर्तकालोप्यजरोवरण्य पायात् पुरुषपुराण परैरचिन्त्यं युगभारमेकः स्तोतुं वहन्योगिभिरप्यशक्यः स्तुत्योद्यमेषु वृषभो न भानो किमप्रवेशे विशति प्रदीप तत्याजशक्रशकनाभिमानं नाहं त्यजामि स्तवनानुबन्धम् स्वल्पेन बोधेन ततोऽधिकार्थं वातायनेनैव निरूपयामि त्वं विश्वदृष्ट्वा सकलैरदृशो विद्वानशेषं निखिलैरवेद्य वक्तुं कियान् कीदृश इत्यशक्य स्तुतिस्ततो शक्तिकथा तवास्तु व्यापीडितं बालमिवात्मदोषैरुल्लाघतां लोकमवापिपस्वं हिताहितान्वेषणमान्द्यभाजः सर्वशजन्तोरसि बालवैद्यः दातान् हरता दिवसं विवस्वा नध्यश्व इत्यच्युतदर्शताश सव्याजमेवं गमयत्यशक्तः क्षणेन दत्सेऽभिमतं नताय उपैति भक्त्या सुमुखसुखानि त्वयि स्वभावादिविमुखस्य दुःखं सदावदात् दुतिरेकरूपं त्वयोत्स्वमादर्श इवावभासि आघादताब्धे स यथा पयोधीर् मेरोशतुङ्गा प्रकृतिस यत्र द्यावा पृथिव्यो प्रथुता तथैव व्यापत्वदीया भुवनान्तराणि तवानवस्था परमार्थतत्त्वं त्वया न गीतः पुनरागमस्य दृष्टं विहाय त्वमद्रष्टमैषीर्विरुद्धवृत्तोऽपि समञ्जसत्वं स्मरसुदग्धो भवतैव तस्मिन् नुद्धूलितात्मा यदि नाम शम्भुः असेतवृन्दोपहतोऽपि विष्णु किं गृह्यते येन भवान् जागः स नीरजाः शादपरो भवान् वा तद्दोष किन्त्रेव न ते गुणित्व स्वतोऽम्बुरासेर्महिमान् देव स्तोकापवादेन जलाशयस्य कर्मस्थितिं जन्तुरनेकभूमिं नयत्सुमासा च परस्परश त्वं नेत्रभावं हितयोर्भवाब्धो
जिनेन्द्रनौनाविकयोरिवाक्यं सुखाय दुःखानि गुणाय दोषान् धर्माय पापानि समाचरन्ति तैलाय बाला सिकतासमूह निपीडयन्ति स्फुटमत्वदीया विशापहारं मणिमौषधानि मन्त्रं समुद्रीशरसायनं च भ्रम्यन्त्यहो न तमिति स्मरन्ति पर्यायनामानि तवैव तानि चित्तेन किञ्चित् कृतवानसि त्वं देव कृतश्चेतसि येन सर्वं हस्ते कृतं येन जगद्विचित्रं सुखेन जीवत्यपि चित्यभायः त्रिकालतत्त्वं तमवै स्त्रीलोकी स्वामीति संख्या नियतेरस्मीशं बोधाधिपत्यं प्रति न भविष्यं स्थिन्येऽपि चेद्व्याप्यतमूनपीदम् नाकोशपत्युपरिकल्मरम्यं नागम्यरूपशतवोपकारी तस्यैव हेतुः सुसुखशभानो हृद्भित्रचत्रमिवाधरेण क्वपेक्ष क्व स्वं क्व सुखोपदेश स चेत् किमिच्छा प्रतिकूलवादः क्वासो क्व वा सर्वजगत्प्रियत्वं तन्नो यथा तथ्यमवेचितं ते तुङ्गात्फलं यत्तदकिञ्चना च प्राप्यं समृद्धानधनीश्वराधे निरम्बसोपूच्यतमादिवाद्रे नैकापि निर्याति धुनीपयोधि त्रैलोक्यसेवा नियमाय दण्डं दद्रे यदिन्द्रो विनयेन तस्य तत्प्रातिहार्यं भवतः कृतस्य तत्कर्मयोगाद्यदि वा तवास्तु श्रिया परं पश्यति साधुनीश्व श्रीमान्न कश्चित् कृपणं तदन्त्य यथा प्रकाश स्थितमन्धकार स्थायीक्षतेशो न यत्तथा तमस्तम् स्ववृत्तिनिःश्वासनिमेषभाजी प्रत्यक्षमात्मानुभवेऽपि मूढः किं चाखिल ज्ञेयविवर्तिबोध स्वरूपमध्यक्षमवैति लोकः तस्यात्मजस्तस्य पितेति देव तम् एव गायन्ति कुलं प्रकाश तिद्धेऽपि नन्वाश्मनिमीट्यवश्यं पानो कृतं हेम पुनस्त्यजन्ति दत्तस्त्रीलोक्यां पटहो विभूता सुरासुरास्तस्य मनांसलाभ मोहशमोहस्त्वयि को विरुद्धो मूलस्य नाशो बलवद्विरोध मार्गस्त्व एको ददृशे विमुक्ते चतुर्गतीनां गहनं परेण सर्वं मया दष्टमिति स्मयेन
त्वं मा कदाचित् भुजमालुलोक स्वर्भानुरर्कर्षहवीर्भुजोऽम्भ कल्पान्तवातोऽम्बुनिधेर्विघात संसारभोगस्य वियोगभावो विपक्षपूर्वाभ्युदयास्वदन्ति अजानस्तत्त्वा नमतः फलम् यत्याजनतोऽन्ययं न तु देवतेति हरिन्मणिका च धिया दधान स्तं तस्य बुद्ध्या वहतो न रिक्तः प्रशस्तवाचश्चतुराकषाये ददर्श देवव्यवहारमाहुः गतश दीपश हि नन्दितत्वं दृष्टं कपालश च मङ्गलत्वं नानार्थमेकार्थमदस्वदुक्तं हितं वचस्ते निशमय्यवक्तुः निर्दोषतां केन विभावयन्ते ज्वरेण मुक्तः सुगमस्वरेण न क्वापि वाञ्छावव्रते च वक्ते काले क्वचित् कोऽपि यथा नियोग न पूरयाम्यं बुद्धिमित्युदंशो स्वयं विसिततुतिरभ्युतेति गुणागभीरा परमा प्रसन्ना बहुप्रकारा बहवस्तवेति द्रष्टोऽयमन्तस्तवनेन तेषां गुणो गुणानां किमत परेस्ति स्तुत्या परं नाभिमतं हि भक्त्या स्मृत्या प्रणत्या च ततो भजामि स्मरामि देवं प्रणमामि नित्यं केनाप्युपायेन फलं हि साध्यं ततस्त्रिलोकीनगराधिदेवं नित्यं परं ज्योतिरनन्तशक्तिम् अपुण्यपापं परपुण्यहेतुं नमाम्यहं वन्द्यमवन्दितारम् अशब्दमस्पर्शमरूपगन्धं त्वां नीरसं तद्विषयावबोधं सर्वशमातारममेयमन्ये जिनेन्द्रमस्मार्यमनुस्मरामि अभादमन्येरमनसाप्यलङ्घ्यं निष्किञ्चनं प्रार्थितमर्थवृद्धिः विश्वस्य पारं तमद्रष्टपारं पतिं जनानां शरणं व्रजामि त्रैलोक्यदीक्षा गुरुवे नमस्ते यो वर्धमानोऽपि निजन्नुतोऽभूत् प्राग्दण्डशैलपुनराद्रिकल्पः पश्चान्मेरुकुलपर्वतोऽभूत् स्वयं प्रकाशस्य दिवानिशा वा न बाध्यताय शनबाधकत्वं न लाघवं गौरवमेकरूपं वन्दे विभुं कालकलामतीतम् इति स्तुतिं देवविधाय दैन्या द्वरं न याचेतमुपेक्षकोऽसि छायातरुं संश्रयतस्वतशात् कषायया याचितयात्मलाभः अतास्ति सा यदि वोपरोध स्त्वय्येव सक्तां दिश भक्तिबुद्धिं
करिष्यते देव तथा कृपामि को वात्मपोषे सुमुखो न सूरिः वितरति विहिता यथा कथञ्चित् जिनविनताय मुनीशतानि भक्तिः त्वयि नुति विषया पुनर्विशेषाद्दिशति सुखानि यशो धनञ्जयं च इति विशापहारस्तोत्रम्।